श्रीगुरुभ्यो नमः। इदम् अधिकरणं वेगेन समाप्य अग्रिमाधिकरणं गच्छामः। यत्र प्रायेण वक्तव्यं समाप्तमेव, अन्ते किमासीत्? तथा सम्बन्धिनोरेव सम्बन्धिशब्दप्रत्ययव्यतिरेकेण संयोगसमवायशब्दप्रत्ययार्हत्वं न व्यतिरिक्तवस्तुअस्तित्वेन इत्युपलब्धिलक्षणप्राप्तस्य अनुपलब्धेरभावो वस्तुन्तरस्य। वाक्यस्य अन्वये किञ्चित् यत्नः कर्तव्यः। वस्तुन्तरस्य अभावः बोध्यते, वस्तुन्तरं नास्ति इत्युक्ते विलक्षणशब्दगम्यत्वरूप हेतुना वस्तुन्तरत्वं यत् प्राप्यते विलक्षणशब्दगम्यत्वात् इति हेतुना यत्र वस्तुन्तरत्वं प्राप्यते तत्र तेन हेतुना प्राप्तं यद् वस्तुन्तरत्वं तत् न भवति इति समर्थ्यते। कुतः इत्युक्ते संयोगसमवायादिशब्दैः सम्बन्धिन एव उच्यन्ते। सम्बन्धशब्दाः इति ये भवता गृह्यन्ते ते वस्तुन्तरं न बोधयन्ति, किन्तु सम्बन्धिपरा एव भवन्ति इति उच्यते। तावदेव, नूतनः विषयः कोऽपि नास्ति। पश्यन्तु, सम्बन्धिनोरेव सम्बन्धिशब्दप्रत्ययव्यतिरेकेण संयोगसमवायशब्दप्रत्ययार्हत्वं, तत्र संयोगसमवायादिप्रत्ययार्हत्वं कस्य? सम्बन्धिनः एव, सम्बन्धिनोरेव, संयुक्तयोरेव संयोगशब्दप्रत्ययार्हत्वम् इति। एतत् लोके केवलं प्रवृत्तिनिमित्तं दृष्ट्वा उच्यते इति न। यत्र स्वारसिकव्यवहारो भवति तत्र सम्बन्धिन एव गृह्यन्तां सम्बन्धशब्देन इति, अतिरिक्तं वस्तुन्तरं नास्ति। प्रत्ययः नाम बोधः, बोधविषयत्वं, बोधयोग्यत्वं, बोधयितुं योग्यत्वं तस्यैव। सम्बन्धिशब्दजन्यप्रत्ययः, सम्बन्धिशब्दजन्यप्रत्यय एव सम्बन्धिशब्देन सम्बन्धशब्देन च पृथक् पृथक् वस्तुन्तरं न प्रत्याय्यते इत्यर्थः। तावदेव, सम्बन्धिशब्दप्रत्ययं विहाय इत्यर्थः। व्यतिरेकेण इत्युक्ते सम्बन्धिनोरेव सम्बन्धिनोः सम्बन्धिशब्दप्रत्ययविषयत्वमस्ति किल, सम्बन्धिनोः एव खलु सम्बन्धिशब्दप्रत्ययविषयत्वं। तद्वत् संयोगसमवायादि सम्बन्धशब्दप्रत्ययस्यापि विषयः स एव इति। इदानीं पङ्क्त्यर्थं पश्यतु। सम्बन्धिनोरेव सम्बन्धिशब्दप्रत्ययव्यतिरेकेण संयोगसमवायप्रत्ययार्हत्वं सम्बन्धिनोरेव। अवगतं वा? तत्रापि सम्बन्धिनोरेव, तावदेव। पङ्क्त्यर्थः योजनीयः तावदेव, विषयस्तु पूर्वोक्त एव। संयोगसमवायादि शब्दाः सम्बन्धशब्दाः, संयोगसमवायादिशब्दजन्यप्रत्ययः शब्दप्रत्ययः इत्युक्तं। तदर्हत्वं, तद्विषयत्वं कस्य? सम्बन्धिनोरेव। सम्बन्धिशब्दप्रत्ययव्यतिरेकेण केचन शब्दाः वर्तन्ते, तदर्हत्वं वर्तते न मन्तव्यम् इति उच्यते। शब्दप्रत्ययव्यतिरेकेण संयोगसमवायप्रत्ययार्हत्वं सम्बन्धिनोरेव इति। न व्यतिरिक्तवस्तुन्तरास्तित्वेन, व्यतिरिक्तं वस्तुन्तरं किमपि नास्ति सम्बन्धः इति। तादात्म्यादित्येव। व्यतिरिक्त एतत् सर्वं प्रतिज्ञामात्रेण अत्र अस्ति। अस्य उपरि कोडिक्रमाः भवन्त्येव, तत् सर्वम् इदानीं नोच्यते। तथा आपाततः न ग्राह्यं, तथा विवक्षा नास्ति। अत एव तत्र तद्विषये ननु न च वाच्यम् इति किञ्चित् अग्रे गन्तव्यम्। अनन्तरं पश्यामः। मया तद् आरभ्यते चेत् तदुपरि अग्रे गन्तव्यमस्ति, अतः तन्न स्पृशामि। तावदेव, तादात्म्यात् इदानीं वस्तुन्तरम् इति नास्ति, अत्यन्तभिन्नं वस्तुन्तरम् इति नास्ति। तावदेव अस्माकं शिशाधीशितं। कश्चन प्रतीतौ वैलक्षण्यं नास्ति इति वा तथा किमपि नास्ति। प्रतीतौ वैलक्षण्यं वर्तते। लोकव्यवहारोपि इदानीं यथा कृतः तथैव क्रियताम्।
परन्तु अत्यन्तभिन्नं वस्तुन्तरमिति परिगणयितुं योग्यं न तावदेव तत् साधनायैव इदमुक्तम् इति यथा सिद्ध्यति तथा विस्तरेण तत्र विचाराः भवन्ति व्याख्यानेषु अन्यथा इदानीं नीलः इत्युक्ते नीलः इति घटप्रत्ययः प्रयुज्यते खलु तर्हि रूपं नीलरूपं नाम नीलरूपं घट एव वा इति एवम् आपाततः न पृच्छतु नीलरूपम् इत्युक्ते घट एव इति वदामः यतः घटस्यैव अवस्थान्तरं तद् नीलरूपमिति स्वतन्त्रं किमपि नास्ति खलु घटो वा भवेत् पटो वा भवेत् नीलरूपवत्वेन गृह्यमाणः घटो वा स्यात् पटो वा स्यात् यस्य तत् किं प्रतीयते तत् तस्यैव अवस्थान्तरम् इति गृह्यते एतावता सर्वथा वैशेषिकाणां पदार्थकल्पनायाः निराकरणमिति न अत्यन्तभिन्नं वस्तुअन्तरमिति स्वीकृतं खलु अत्यन्तभिन्नं वस्तुअन्तरमिति स्वीकर्तुम् अयोग्यम् इत्येव प्रतीतौ बुद्ध्या सप्तपदार्थाः विविच्य प्रदर्श्यन्ते न तु पृथक् पृथक् अन्यत्र अन्यत्र अवस्थितमिति कृत्वा रूपबुद्धिः गुणबुद्धिः गुणिबुद्धिश्च भिन्ना इति कृत्वा पदार्थभेदः स्वीकृतः तत् सम्यक् न इति न सम्यगेव परन्तु अत्यन्तभिन्नं वस्तुअन्तरमिति कल्पने कश्चन विमर्शः क्रियते अत्यन्तभिन्नं वस्तुअन्तरं नाम घटपटयोरिव तदपेक्षया किञ्चित् वैलक्षण्यं त्वयापि आलोचनीयम् आसीत् खलु तत् कुतः न आलोचितम् इत्येव तर्हि भेदाभेदः स्वीक्रियताम् इदानीमपि स्वल्पः भेदः अपेक्षते नास्ति इति न भेदाभेदेन स्वीक्रियतां साङ्ख्याः यथा स्वीकुर्वन्ति तथा स्वीक्रियतां सर्व तद्वदेव गुणगुणिनोरपि अयुतसिद्धेषु सर्वत्र तथैव सर्वत्र तथैव तदुपरिक्ता बुद्धिर्दृश्यते इत्येव नीलो घटः इति बुद्धिः न केवलभेदं विषयीकरोति नापि केवलम् अभेदं किन्तु भेदाभेदं विषयीकरोति इति समर्थ्यते तद्वदेव एवञ्च भेदाभेदेनापि उपपत्तौ केवलभेदः अत्यन्तभेदो न कल्पनीयः इत्यत्रैव तात्पर्यं तथा च अत्यन्तभिन्नं वस्तुन्तरम् इति स्वीकृत्य सप्तपदार्थादिकल्पना या कृता सा न युक्ता इत्येव अस्तु न वस्तुन्तरत्वेन इत्युक्ते अत्यन्तव्यतिरिक्तवस्तुन्तरत्वं वस्तुन्तरास्तित्वं स्वीकृत्य इदं न उपपादनीयम् इति उपलब्धिलक्षणप्राप्तस्य अनुपलब्धेः अभावो वस्तुन्तरस्य कथम् अन्वयकर्तव्यः वस्तुन्तरस्य अभावः कुतः अनुपलब्धेः वस्तुन्तरं कथं प्राप्तम् उपलब्ध्या प्राप्तस्य पृथक् उपलब्ध्या प्राप्तं वस्तुन्तरं तस्य वस्तुन्तरस्य अनुपलब्धेः हेतोः अभावः पंक्तिं पश्यतु अत्रैव क्लेशो भवति उपलब्धिलक्षणेन प्राप्तस्य वस्तुन्तरस्य अनुपलब्धेरेव यदि उपलब्धिं प्रमाणीकृत्य भवता वस्तुन्तरम् इदम् इति समर्थ्यते तर्हि यदा उपलब्धिर्न भवति इति मया उच्यते तर्हि वस्तुन्तरं न इत्यपि स्वीकर्तव्यं किल इति पंक्त्यर्थः उपलब्धिलक्षणप्राप्तस्य वस्तुन्तरस्य अनुपलब्धेः उपलब्धिर्नाम विलक्षणशब्दगम्यत्वरूपा उपलब्धिः गृहीता उपलब्धिः नाम विलक्षणशब्दगम्यत्वरूपा उपलब्धिः तद् हेतुः कृत्य खलु इदानीं पदार्थवैलक्षण्यं समर्थ्यते गुणवाचकशब्दाः अन्ये गुणिवाचकशब्दाः अन्ये सम्बन्धवाचकशब्दाः अन्ये क्रियावाचकशब्दाः अन्ये इत्येवं स्वीकृत्य सप्तपदार्थकल्पना कृता शब्दाः भिन्नाः भवन्ति लोके व्यवहाराश्च भिन्नाः भवन्ति परन्तु परीक्ष्यमाणे एकस्यैव एकम् एव पदार्थम् आश्रित्य अन्ये सर्वे वर्तन्ते इत्यपि स्थितिरस्ति तर्हि तस्यैव अवस्थान्तरम् एतत् सर्वम् इति परिकल्प्य यदि अग्रे गच्छामः तर्हि भवदुक्ता या सप्तपदार्थकल्पना अत्यन्तभेदं पुरस्कृत्य कृता सा भग्ना भवति तावदेव नैल्यम् इति किञ्चित् वस्तु प्रदर्शिताम् तत्र नैल्यम् इति तदस्तु शाब्दबोधमात्रेण न तथैव
नैल्यं नाम किञ्चित् द्रव्यम् अनादाय नैल्यं न प्रदर्शयितुं शक्यते नैल्यम् इति भवता तदेव नैल्यम् इति उच्यतां किञ्चित् पटनैल्यं वा घटनैल्यं वा किञ्चित् बुद्धौ आगच्छति तदेव वस्तुअन्तर अनुपरक्तं नैल्यं किञ्चित् बुद्धौ आरोह्यतां पश्यामः न शक्यते किञ्चित् प्रसिद्धवस्तु बुद्धौ आगच्छति किल तदेव उच्यते अन्यत् किमपि नास्ति वस्तु किञ्चित् अनादाय केवलं नैल्यं किञ्चित् बुद्धौ आनीयतां न आनेतुं शक्यते तर्हि अत्यन्तभेदेन किञ्चित् पदार्थान्तरम् इति न कल्पनीयम् इदानीं शाब्दबोधः इत्यपि मम विवक्षा नास्ति विशिष्य शब्देन कदाचित् प्रत्यक्षसिद्धस्य उल्लेखो भवति शब्देन उल्लेखस्य शाब्दबोधः एव नास्ति इति न परन्तु प्रत्यक्षप्रतीतेरभिलापो वा शुद्धवाक्यप्रयोगेन जायमानबोधो वा यत्किमपि भवतु सर्वथापि गुणादिप्रत्ययाः यदा जायन्ते किञ्चित् गुण्युपरक्तवेषेणैव जायन्ते अस्त्येव अतः तत्र तस्यैव अवस्थान्तरम् अनेन शब्देन उक्तम् इत्येव ग्राह्यम् इति तदादाय उच्यते तदपेक्षया विशेषो नास्ति नापि सम्बन्धिविषये सम्बन्धशब्दप्रत्ययः सम्बन्धिविषयत्वे सम्बन्धशब्दप्रत्यययोः सततभावप्रसङ्गः अपेक्षया इत्युक्तोत्तरत्वात् स्वरूपेण वा किञ्चित् औपाधिकबाह्यरूपमादाय वा इदं सर्वं भवति इति किं सम्बन्धिविषयत्वे अत्र व्याख्याने अस्ति न हि अङ्गुलिद्वयस्य नैरन्तर्यव्यतिरेकेण संयोगः उपलभ्यते संयोगः इत्युच्यते सम्बन्धशब्दः संयोगो नाम कः अङ्गुलिद्वयसंयोगः इदानीं विभागः इदानीं संयोगः इत्युच्यते एवं विभागः संयोगो नाम किं नैरन्तर्यम् इत्यर्थः एवं खलु अङ्गुलिद्वयस्य नैरन्तर्यव्यतिरेकेण संयोगः इति किमपि वस्तुन्तरं न अस्माकम् उपलभ्यते इति वदति रत्नप्रभायां व्याख्यानं न हि अङ्गुलिद्वयस्य नैरन्तर्यव्यतिरेकेण संयोगः उपलभ्यते समवायस्तु न कस्यापि क्वचिदपि अनुभवमारोहति भवतापि नाङ्गीक्रियते प्रत्यक्षं नास्ति इत्येव भवतामपि मतम् इति नापि सम्बन्धिविषयत्वे सम्बन्धशब्दप्रत्यययोः सततभावप्रसङ्गः स्वरूपबाह्यरूपापेक्षया सन्ततं वा सततं वा भवतु नापि सम्बन्धिविषये सम्बन्धशब्दप्रत्यययोः तदेव सततभावप्रसङ्गः इत्युक्तं खलु सर्वदा स्यात् अभेदात् इति आपादनं यदि भवदुक्तरीत्या ऐक्यं स्वीक्रियते अस्मदुक्तरीत्या भेदो न स्वीक्रियते तर्हि सर्वदा इयं प्रतीतिः स्यात् खलु सम्बन्धिनोः सत्वात् सम्बन्ध एवं अवगतं खलु संयुक्तयोः सत्वात् संयोगाभावकालेपि संयोगसंयुक्तयोः ऐक्यं भवता उच्यते चेत् संयोगबुद्धिः स्यात् इति अस्माकम् उपरि आपादनं तस्य खण्डनम् एवं न स्वरूपबाह्यरूपापेक्षया उक्तोत्तरत्वादिति एवं न भवति भवता आपादनं कर्तुं न शक्यते मया ऐक्ये स्वीक्रियमाणेपि स्वरूपपररूपाभ्यां शब्दप्रत्ययानां व्यवस्था कर्तुं शक्यते सम्बन्धिनोः स्वरूपेण यदा बोधनं कर्तव्यं तर्हि सम्बन्धिवाचकशब्दाः प्रयोक्तव्याः सम्बन्धिनोरेव सम्बन्धविशिष्टरूपेण यदा बोधनं कर्तव्यं तदा सम्बन्धवाचकाः शब्दाः प्रयोक्तव्याः इत्येवं स्वरूपपररूपाभ्याम् एकस्यैव वस्तुनः बोधनाय भिन्ना भिन्ना शब्दाः लोके व्यवस्थिताः घटस्यैव स्वरूपेण बोधनम् एकं किञ्चित् गुणविशिष्टतया बोधनं किञ्चित् क्रियाविशिष्टतया बोधनं सम्बन्धविशिष्टतया बोधनम् एवं बोधनं तु पृथक् पृथक् अपेक्षते एकस्यैव वस्तुनः भिन्नभिन्नरीत्या बोधाः अपेक्षन्ते इति कृत्वा तदर्थं लोके अनेकविधाः शब्दाः गुणप्रवृत्तिनिमित्तकाः क्रियाप्रवृत्तिनिमित्तकाः सम्बन्धप्रवृत्तिनिमित्तकाः
जातिप्रवृत्तिनिमित्तकाः एवं शब्दाः अनेके व्यवस्थिताः प्रयुज्यन्तां शब्दव्यवहारस्तु अन्यथा कर्तव्यः इति नास्ति तावता अत्यन्तभिन्नं वस्तुन्तरम् एतत् सर्वम् इति न सिद्ध्यति इत्येव अयं विषयः समाप्तः इतः परं पूर्वोक्त एव विषयः पुनः स्मार्यते तथा मनसाम् अप्रदेशत्वान् न संयोगः सम्भवति अणुद्वयसंयोगः भवता उपपादनीयः आत्ममनस्संयोगः उपपादनीयः एतत् सर्वम् उपपादयितुं न शक्यते कुतः आत्ममनसाम् अणूनाम् आत्मनः मनसश्च एवम् अणूनाम् एवम् आत्ममनसोश्च त्रयाणां मिलित्वा ग्रहणे आत्ममनसां त्रयाणां प्रदेशो नास्ति निरवयवत्वात् प्रदेशो नास्ति इति कृत्वा कथं संयोगः निरूप्यते संयोगो न सम्भवति प्रदेशवतो द्रव्यस्य प्रदेशवता द्रव्यान्तरेण संयोगदर्शनात् तदा पृच्छति कल्पिताः प्रदेशाः अन्वात्ममनसां भविष्यन्ति इति चेत् न अविद्यमानार्थकल्पनायां सर्वार्थसिद्धिप्रसङ्गात् तत्र कल्पिताः अवयवाः सन्ति इति कृत्वा किमपि सिद्ध्यति वा कल्पितेन पदार्थेन वास्तविकं कार्यं न सिद्ध्यति यदि सिद्ध्यति इत्युच्यते तर्हि मयापि व्यवस्थाप्यते एवम् अद्वैतिनां प्रक्रियायां वर्तते उतः मिथ्यात्वव्युत्पादनाय वयं प्रवृत्ताः सत्यत्वव्युत्पादनाय प्रवृत्तैः भवद्भिः कल्पितेन किञ्चित् अकल्पितं सिद्ध्यति इति भवता न वक्तव्यं मया उच्यते तावदेव कल्पिताः प्रदेशाः अन्वात्ममनसां भविष्यन्ति इति चेन्न अर्थकल्पनायां सर्वार्थसिद्धिप्रसङ्गात् अविद्यमानेन अर्थेनापि किञ्चित् भवति इति उच्यते चेत् सर्वमपि यत्किञ्चित् भवतु सिद्धिप्रसङ्गात् अविद्यमानार्थकल्पनायां सर्वार्थसिद्धिप्रसङ्गात् इयानेव अविद्यमानो विरुद्धः अविरुद्धो वा अर्थः कल्पनीयो न ततो अधिकः इति नियमहेत्वभावात् पश्यन्तु एतावदेव कल्पनीयम् एतदपेक्षया अधिकं न कल्पनीयम् इति को नियमः प्रदेशं विनापि संयोगो भवति प्रदेशं विनापि संयोगो भवति इत्युच्यते चेत् अद्वैतमार्गम् आगच्छतु निर्गुणब्रह्मणः सकाशादपि सृष्टिर्भवति इति कल्पने किं तव छिन्नं यानेव अविद्यमानो अविरुद्धः अर्थः कल्पनीयः विरुद्धो वा अविरुद्धो वा अर्थः एतावानेव कल्पनीयः एतदपेक्षया अधिकं न कल्पनीयम् इत्यत्र किमपि नियामकं नास्ति कल्पनायाश्च स्वायत्तत्वात् प्रभूतत्वसम्भवाच्च प्रभूतत्वं नाम अप्रतिष्ठितत्वं भवति केवलकल्पनायाः अन्ततो गत्वा वैशेषिकेण किं वक्तव्यं गौरवम् अधिककल्पनायां गौरवम् अतः एतावदेव कल्पनीयम् अगत्य किञ्चित् कल्प्यते तदपेक्षया अधिकं न कल्पनीयम् इति गौरवमात्रम् आलोच्य व्यवस्थां कुर्वन्ति परन्तु गौरवपरिहाराय अपि एवमेव कल्पनीयं वा अन्यदेव कल्पनीयं वा इत्यत्र इतोपि चिन्तनं कर्तव्यं सर्वथापि अन्ततो गत्वा किञ्चित् कल्पनीयम् आपतितं तत्कुतः दृष्टानुसारेण व्यवस्थां कर्तुम् आगत्य एतावत्पर्यन्तम् आगतम् अन्ततो गत्वा किञ्चित् न शक्यते तत्र प्रकारान्तरेण उक्तं वयं तु किम् उपदिशामः दृष्टानुसारेण सर्वं कल्पयितुं यत्नः आदौ एव न क्रियतां श्रुत्यर्थं परीक्ष्य तत्र अन्यथानुभवत्या किञ्चित् कल्पनीयं भवति सा तु श्रुत्यनुग्राहिका कल्पना श्रुत्यनुसारिणी कल्पना सा अनुस्रियताम् अन्ततो गत्वा भवताम् अपि एवम् इयं गतिश्चेत् वयं मिलित्वा किं कुर्मः श्रुत्यर्थं परीक्ष्य श्रुति किं वदति इति तात्पर्यं पर्यालोचयामः तात्पर्येण निर्णीयमानः अर्थः उपपादनीयः इति भविष्यति तदानीं प्रक्रिया कल्पनीया खलु अवश्यं कल्पनीया किञ्चित् दृष्टविरोधेनापि कल्पनीयं स्यात् भवतु भवतापि दृष्टविरोधेन कल्प्यते तर्हि श्रुत्यर्थनिर्णयाय तदनुपपत्या आश्रयमाणः दृष्टविरोधिनी कल्पना सा सोढव्या केवलं गौरवलाघवम् अत्र परीक्षया इति न इति अन्ततो गत्वा सः वैशेषिकः शिक्षणीयः न च वैशेषिकैः कल्पितेभ्यः षड्भ्यः पदार्थेभ्यः अन्ये अधिकाः शतं सहस्रं वा अर्थाः न कल्पयितव्याः इति निवारको हेतुरस्ति इति कयाचित् युक्त्या कल्प्यते चेत् इतोपि अधिकाः पदार्थाः केचन
कैश्चित् कल्प्यन्ते वादिभिश्चेत् न कल्पनीयमिति किं निवारकं कारणं किमस्ति? कारणम् अस्ति इत्युक्ते गौरवम् इति सः वदेत्। गौरवम् इति न, भवता एकया पद्धत्या कल्पना कृता, मया अन्यया पद्धत्या अन्या काचन कल्पना क्रियते इत्युक्ते सत्यं, तदपि तया रीत्या तदपि सम्यक्, अनया रीत्या एतदपि सम्यक् इति वक्तव्यम् आपतति। एकं सप्तविधम् उपाधिं विभाजक उपाधिम् आलोच्य सप्तपदार्थाः कल्पिताः, अन्यस्तु अन्यया रीत्या पुनश्चतुर्विधः इति उच्यते खलु। एकया रीत्या तद्विधम् इत्युक्ते पुनः प्रकारान्तरेण चतुर्विधम् इति वक्तुं शक्यते खलु, अनयोर्विरोधो नास्ति, तदुच्यते। भिन्नभिन्न उपाधि विभाजक उपाधिमादाय भिन्नभिन्नरीत्या कल्पना केन वारयितुं शक्यते? तत्र चिन्तापि कर्तुं न शक्यते। भवदीयविभाजकोपाध्यनुसारेण सप्तपदार्थाः सिद्धाः, अन्यदीयविभाजकोपाध्यनुसारेण षोडशपदार्थाः सिद्धाः। भवत् सुहृद्गोष्ठ्यामेव वर्तते, अन्ये इतोपि अन्यान् विभागान् अन्ये कुर्युः, तर्हि सर्वमेतदस्तु इत्युक्ते कीदृशी शास्त्रव्यवस्था स्यात्? अतः कल्पनायाः निरङ्कुशत्वात् एतादृशकल्पनस्य एवमेव पर्यवसानम् इति। तस्मात् यस्मै कस्मै यद्यत् रोचते तत् सिद्ध्येत्। यस्य कस्यापि वादिनः यत्किञ्चित् रोचते सः तदनुसारेण प्रपञ्चव्याख्यानं कुर्यात्। तर्हि त्वया किं वक्तव्यं स्यात्? मया तु एवं क्रियते, भवान् तथा करोतु इत्येव वक्तव्यं स्यात्, एवं खलु? तथा च निष्कृष्टा काचन व्यवस्था केनापि न उपपादिता इति स्यात्। अन्येव व्यसनी मुक्तान् पश्यन्तु, अन्येव व्यसनी मुक्तानामपि पुनरुक्तिं अस्ति वा? अत्र न दृश्यते एव पङ्क्ति, वदतु। दुःखभोगः संसार एव मास्तु प्राणिनाम् इति कश्चित् कल्पयेत्। अन्यो वा व्यसनी मुक्तानामपि पुनरुत्पत्तिं कल्पयेत्, कस्तयोर्निवारकः स्यात्? तदीयरीत्या तस्य काचन युक्तिः। भोः एवं न दृष्टं खलु? कयाचित् व्याप्त्या तेन कल्प्यते। यः कोऽपि कल्पकः कयाचित् व्याप्त्या खलु कल्पनं करोति। सा व्याप्तिः भवता भञ्जनीया चेत् क्वचित् व्यभिचारप्रदर्शनीयः। व्यभिचारप्रदर्शनं नाम किम्? अन्यत्र तथा न दृष्टम् इति, क्वचित् सन्दर्भं प्रदर्श्य तत्र एवं न दृश्यते इति खलु सः निवारणीयः। सः किं वदेत्? भोः सत्यम्, अन्यत्र तथा न दृष्टम्, अत्रैव इदं विशिष्य इयं कल्पना मया क्रियते इत्युक्ते भवान् कथं निवारयेत्? एतत् सर्वं केवलम् उपहासार्थं वाक्यमिति न मन्तव्यं, तदर्थं मया उच्यते। तत्र जल्पकथायाम् एवमेव रीतिः। स्वतन्त्रकल्पनायाम् आश्रयमाणायां कीदृशी दुर्गतिर्भवति इति सम्यक् शिक्ष्यते, केवलम् उपहासं कर्तुमिति न। अन्यथा आपाततः किमपि भाष्यकारैः लिखितम् इति प्रतीयेत। यतोहि भोः मुक्तानां पुनरुत्पत्तिर्भवतु इत्युक्ते झटिति अस्माभिः निवारयितुं शक्यते किल? कथं निवारयति इति प्रष्टव्यं। श्रुतिविरोधः इति न प्रष्टव्यं। युक्त्या कल्पनम् आरब्धं त्वया, श्रुतिविरोधः इति न वक्तव्यं। मुक्तानामपि पुनरुत्पत्तिरस्तु इति कश्चित् कल्पयति व्यसनी, अथवा संसार एव मास्तु इत्युक्ते काचन युक्तिः भवता वक्तव्या। तथा न भवति। यदि एवं स्यात् तर्हि एवं स्यात् इति कश्चन तर्कः उच्यते। सः तर्कः अन्यत्र अस्तु, अत्र त्यज्यताम्, अस्मिन् विषये त्यज्यताम् इति सः वादी वदिष्यति। तत् किञ्चित् कल्पनां कृत्वा सः साधयिष्यत्येव। तर्हि अन्यत्र सर्वत्र दृष्टम्, अत्र कथं तस्य भङ्गो भवति इत्युक्ते सत्यम् अगत्या त्यज्यते इत्युच्यते। भवतापि अगत्या त्यज्यते। एवं यदि दार्शनिकेषु कलहे आरब्धे कः कं पक्षं स्थिरीकुर्यात् इति, यः श्रुत्यनुसारी तेनैव किञ्चित् तत्र निर्णयः कर्तुं शक्यते इति अभिप्रायः। कस्तर्हि तयोर्निवारकः स्यात्? किञ्चान्यत्
द्वाभ्यां परमाणुभ्यां निरवयवाभ्यां सावयवस्य द्विणुकस्य आकाशेनैव संश्लेषानुपपत्तिः एवं किल द्वाभ्यां परमाणुभ्यां निरवयवाभ्यां सावयवस्य द्विणुकस्य आकाशेनैव संश्लेषानुपपत्तिः द्विणुकं सावयवं द्विणुकस्य प्रदेशः वर्तते तर्हि सम्बध्यतां परमाणोः नास्ति निरवयवत्वात् तर्हि संश्लेषो न भवति यथा अन्यथा विभुद्वयसंयोगः स्वीक्रियतां विभुद्वयसंयोगः किमर्थं न स्वीक्रियते अवयवो नास्ति किल आकाशादीनाम् आकाशात्मनोः संयोगो नास्ति इत्युक्ते अवयवो नास्ति इति प्रदेशो नास्ति स्वकीयः कोऽपि प्रदेशो नास्ति तेनैव कारणेन परमाणोरपि संयोगः वारणीयः स्यात् कार्यकारणद्रव्ययोः आश्रित आश्रयभावो अन्यथा नोपपद्यते तदस्ति न हि आकाशस्य पृथिव्यादीनाञ्च जतुकाष्ठवत् संश्लेषोऽस्ति आकाश विभुद्वयसंयोगोऽपि नास्ति विभूनां मूर्तद्रव्येण सह संयोगोऽपि अस्ति इति भवता उच्यते सर्वमूर्तद्रव्यसंयोगित्वं विभुत्वमिति मूर्तद्रव्ये सह संयोगो वर्तते इति उच्यते परन्तु किं जतुकाष्ठयोः संश्लेषः यथा मूर्तपदार्थानां घटपटयोः संश्लेषः यथा तथा निरूपयितुं शक्यते वा तथा न किञ्चित् अन्यादशमिति किम् अन्यादशत्वं कल्पितावयवैः संयोगः इति घटपटयोस्तु स्व अवयवैः संयोगः स्व अवयवैः कृताः प्रदेशाः तत्र वर्तन्ते तत्र संयोगः इति आकाशस्य घटेन संयोगस्तु कथम् आकाशस्य कः प्रदेशः न कल्पितप्रदेशमादाय संयोगः इति तर्हि त्यक्तम् अत्र यद् अनुसृतं तत् तत्र त्यक्तम् इत्येव यदि बौद्धिकं वैलक्षण्यमादाय पदार्थभेदाः कल्प्यन्ते एते सर्वेपि पृथक् कुतो न कल्प्यन्ते संयोगाः द्विधाः एवं व्यवस्था क्रियते वा न दृश्यते न क्रियमाणा दृश्यते संयोगो द्विधः इति श्रुतं वा घटाकाशसंयोगः घटघटसंयोगश्च प्रतीतिस्तु विलक्षणा घटपटसंयोगापेक्षया घटाकाशसंयोगस्तु विलक्षण एव वक्तव्यः सः न आद्रियते भवता सावयवस्य द्विमुखस्य संश्लेषानुपपत्तिः इति वा आकाशेन परमाणुभ्यां द्विमुखस्य संश्लेषः न उपपद्यते इति वा द्विणुकस्य परमाणुभ्यां संश्लेषः इति विवक्षा नास्ति द्विणुकस्य इव इति मया योजितं द्विणुकस्य भवति न भवति सावयवस्य द्विणुकस्य आकाशेन सावयवस्य द्विणुकस्य संश्लेषः एवं स्वीक्रियताम् आकाशेन सह सावयवस्य द्विणुकस्य संश्लेषो भवति आकाशेन परमाणोः संश्लेषो भवति वा परमाणुद्वयस्यापि परमाणुभ्यां निरवयवाभ्यां तथैव भोः सम्यगेव परमाणुद्वयसंयोगविषये नोच्यते परमाणूनाम् आकाशेन सह संयोगः द्विणुकानाम् आकाशेन सह संयोगः अनयोर्वैलक्षण्यं वक्तव्यम् इति युक्तिस्तु सा एव परमाणूनाम् आकाशेन सह संयोगः वक्तव्यः भवता वक्तव्यः परमाणु आकाशसंयोगः वक्तव्यः परन्तु परमाणूनामपि निरवयवत्वम् आकाशस्यापि निरवयवत्वं द्वयोरपि निरवयवत्वेपि संयोगो भवति इत्युच्यते चेत् विभुद्वयसंयोगोऽपि कुतस्त्यज्यते अवगतं खलु द्विणुकस्य तु सावयवत्वात् द्विणुकस्य आकाशेन सह संयोगः सम्यक् उपपादयितुं शक्यते सम्यक् इति न तदपि घटपटयोः संयोगवत् न एवञ्च इदानीं किं जातं घटपटयोः संयोगः एकविधः घट आकाशसंयोगः एकविधः परमाणु आकाशसंयोगः पुनः अन्यविधः यथा परमाणुरपि निरवयवत्वम् आकाशस्यापि निरवयवत्वं द्विणुकं मया अत्र भाष्यकारैः द्विणुकं स्वीकृतम् आद्यः अवयवी इति स्वीकृत्य एवञ्च एकः सावयवः अन्यः निरवयवः उभयमपि निरवयवम् उभयमपि सावयवम् इति संयोगस्त्रिविधः भविष्यति
द्वाभ्यां परमाणुभ्याम् इति नोक्तं खलु उक्तं वा द्वाभ्यां परमाणुभ्यां निरवयवाभ्याम् अत एव मया तथा आरम्भे तथा व्याख्यातम् अस्तु द्वाभ्यां परमाणुभ्यां च द्वाभ्यां परमाणुभ्यां परस्परं परमाणुभ्याम् आकाशेन सह परमाणुभ्याम् आकाशेन सह द्वणुकस्य आकाशेन सह इव तुल्यं न भवति इति संश्लेषः एकरूपो न भवति अस्तु अग्रे गच्छामि कार्यकारणद्रव्ययोः आश्रिताश्रयभावः अन्यथा नोपपद्यते इत्यवश्यं कल्प्यः समवायः इति चेत् तत्र समवायः अवश्यं कल्पनीयः कुतः कार्यकारणयोः आश्रयाश्रयीभावः इह तन्तुषु पटः इत्येवं तन्तुआश्रितः पटः प्रतीयते तन्तुआश्रितः पटः प्रतीयते कारणं तन्तुः कार्यं पटः तर्हि कार्यकारणद्रव्ययोराश्रिताश्रयभावः आश्रितः कार्यम् अवयवी आश्रयः कारणं तन्तुः तयोः आश्रयाश्रयीभावः अन्यथा नोपपद्यते इत्यवश्यं कल्प्यः समवायः इति चेन्न इतरेतराश्रयत्वात् कुतः कार्यकारणयोर्हि भेदसिद्धौ आश्रिताश्रयभावसिद्धिः आश्रिताश्रयभावसिद्धौ च तयोर्भेदसिद्धिः इति कुण्डबदरवत् इतरेतराश्रयता स्यात् कुण्डबदरयोः कथं पश्यतु बदरमिति फलं कुण्डे वर्तते कुण्डं पात्रं बदरं कुण्डे वर्तते कुण्डाख्यं पात्रं कुण्डे वर्तते इत्युक्ते तत्र कुण्डबदरयोः प्रत्यक्षतः अत्यन्तभेदसिद्धः अनन्तरम् आश्रयाश्रयीभावः निरूप्यते अत्र तु समवायसिद्ध्या आश्रयाश्रयीभावः आश्रयीभावसिद्ध्या समवायसिद्धिः इति अन्योन्याश्रयः स्यात् अस्ति इति वैशेषिकाणाम् अनुभवः सः सर्वसम्प्रतिपन्नः अनुभवो नास्ति पटे तन्तुः इत्येव प्रतीतिः पटे तन्तुः एवं खलु प्रतीतिः अतः शास्त्रीया प्रतीतिः इत्युच्यते तन्तुषु पटः इति स्वारसिकी प्रतीतिस्तु मम पटे बहवस्तन्तवः सन्ति इत्येव प्रतीतिः परन्तु पटतन्तोर्मध्ये तन्तवः खलु पूर्वसिद्धाः इति कृत्वा तन्तुषु पटः उत्पन्नः इति आदाय तथा वक्तव्यम् इयं प्रतीतिस्तु तन्तवः पटः इत्यपि अस्ति तत्र का गतिः तदपि न तन्तुषु पटः इति प्रतीतिरस्ति इति स्वीकुर्मः स्वीकारेपि तन्तवः पटः इत्यपि अस्ति खलु सापि प्रतीतिः तस्यापि व्यवस्था कर्तव्या तन्तव एव ओतप्राभवेन स्थिताः पटः इत्यपि अस्ति तर्हि सर्वं व्यवस्थापनीयं चेत् एकां काञ्चन प्रतीतिमेव आदाय भवता पदार्थकल्पना न कर्तव्या सर्वाः प्रतीतयः परीक्षणीयाः इति न हि कार्यकारणयोर्भेदः आश्रिताश्रयभावो वा वेदान्तवादिभिरभ्युपगम्यते कारणस्यैव संस्थानमात्रं कार्यम् इत्यभ्युपगमात् अस्मान् प्रति यदा वक्तव्यम् अथवा साङ्ख्यान् प्रति वा वक्तव्यं तदा कार्यकारणयोः भेदः नास्ति इत्युक्ते अत्यन्तभेदो नास्ति इति अत्यन्तभेदो नास्ति भेद एव नास्ति इति न हि कार्यकारणयोः भेदः इत्युक्ते अत्यन्तभेदः आश्रिताश्रयभावो वा वेदान्तवादिभिरभ्युपगम्यते कारणस्यैव संस्थानमात्रं कार्यम् इत्यभ्युपगमात् किञ्च अन्यत् परमाणूनां परिच्छिन्नत्वात् यावत्यो दिशः 6, 8, 10 वा तावद्भिरवयवैः सावयवाः ते स्युः तत्र परमाणूनां प्रदेशो नाम कः अन्ततो गत्वा स्वकीय आरम्भक अवयवकृतः प्रदेशः न निरूपयितुं शक्यते तर्हि दिक्सम्बन्धकृतप्रदेशः इति कश्चन व्यवहारः अस्ति प्राचीनसम्प्रदायानुसारेण अस्ति दिक्सम्बन्धो वर्तते खलु परमाणोः प्रदेशो नाम दिक्सम्बन्धः इति एका कल्पना वर्तते एवञ्च किमर्थं नाम प्रदेशवतः एव संयोगो भवति खलु इति पृष्टे तस्य उत्तरं वक्तव्यं किम् उत्तरं सत्यं परमाणुरपि प्रदेशो वर्तते यद्यपि आरम्भकावयवकृतप्रदेशो नास्ति तथापि परमाणोः प्रदेशो वर्तते कः प्रदेशः दिक्सम्बन्धः दिक्सम्बन्धकृतप्रदेशः दिक्सम्बन्ध एव प्रदेशः इति वा भवतु
दिक्सम्बन्धकृतः कश्चन प्रदेशः इति वर्तते इति वा स्वीक्रियताम्। तर्हि दिक् इति कति दिशः वर्तन्ते, तदनुसारेण प्रदेशाः भिन्ना भिन्ना भवन्ति। अस्तु, यावत्यो दिशः 6 वा 8 वा 10 वा दिशां परिगणनमस्ति, 10 वा, तावद्भिरवयवैः सावयवास्ते स्युः परमाणवः, सावयवास्ते स्युः, सावयवत्वाद् अनित्याश्च इति। इदानीं सावयवत्वं कीदृशमिति, यदि दिक्सम्बन्धेन वास्तविकं सावयवत्वम् आनीतं तर्हि अनित्यत्वम् आयाति, नो चेत् दिक्सम्बन्धेनापि काल्पनिकमेव सावयवत्वं भवता वर्णितं, वास्तविकं सावयवत्वं न वर्ण्यते। तर्हि कथं सः खण्डनीयः इत्युक्ते दिक्सम्बन्धेनापि यत् सावयवत्वं लभ्यते तद् वास्तविकं वा काल्पनिकं वा, काल्पनिकत्वे अनुपयोगः, वास्तविकत्वे अनित्यत्वप्रसङ्गः इति खण्डनीयः इति। तदुपरि किं भवता वक्तव्यं स्यात्, सावयवत्वेपि अनित्यत्वं यत् सावयवं तदनित्यम् इति व्याप्तिः अत्र नाद्रियते इति, अन्यत्र सर्वत्र स्वीक्रियते, अत्र न स्वीक्रियते इत्युक्ते दृष्टानुसारित्वं त्यक्तं, तदेव। यस्त्वं दिग्भेदभेदिनः अवयवान् कल्पयसि त एव मम परमाणवः इति चेत् न। पश्यतु, यांस्त्वं यान् दिग्भेदभेदिनः अवयवान् कल्पयसि, दिग्भेदेन भेदनयोग्यान् अवयवान् कल्पयसि त एव मम परमाणवः इति चेत्, तत्र अवयवः अवयवी इति पृथक् नास्ति, दिक्सम्बन्धेन कश्चित् अवयवः कल्प्यताम् इत्युक्तं खलु। इदानीं नूतनकोटिः, सः अवयव एव परमाणुः, परमाणोः अवयवः इति नोच्यते, दिक्सम्बन्धकृतं किञ्चित् स्वीकृतं खलु, तदेव परमाणुः इति। अवयवः इति यः शब्देन यः व्यवहृतः स एव परमाणुः, परमाणोः अवयवः इति मया नोच्यते इति एका कल्पना। यांस्त्वं दिग्भेदभेदिनः अवयवान् कल्पयसि त एव परमाणवः इति चेत् न स्थूलसूक्ष्मतारतम्यक्रमेण आपरमकारणात् विनाशोपपत्तेः, यथा पृथिवी दुनकाद्यपेक्षया स्थूलतमा वस्तुभूतापि विनश्यति, ततः सूक्ष्मं सूक्ष्मतरञ्च पृथिव्येकजातीयं पृथिव्येकजातीयकं विनश्यति ततो द्विणुकं, तथा परमाणवोपि पृथिव्येकजातीयत्वात् विनश्येयुः इति तत्र आपादनं कृतम्। अत्र रत्नप्रभायां पश्यतु, अयं विषयः निरूपितः। परमाणूनां निरवयवत्वम् अपि अयुक्तम् इत्याह किञ्चेति इति अवतारिका। किञ्चा इति कुत्र अस्ति, किञ्चान्यत् इत्यारभ्य किञ्चेति इत्यवतारिका। परमाणवः सावयवाः अल्पत्वात् घटवत् विपक्षे तेषां दिग्भेदासम्बन्धित्वं न स्यात् आत्मवत् इत्यर्थः। दिग्भेदावधित्वं, दिग्भेदसम्बन्धित्वं न, दिग्भेद अवधित्वं न स्यात् आत्मवत् इत्यर्थः। दिग्भेदं प्रति अवधिः, दिग्भेदस्य अवधिः इत्युक्ते दिगुपाधिः इत्यर्थः। इत्युक्ते प्राची, इयं प्राची, इयं प्रतीची इत्येवम् उच्यते चेत् किञ्चित् अवधिं पुरस्कृत्य खलु, किञ्चित् अपेक्ष्य खलु प्राची इत्युच्यते। इदमेव दिग्भेदं प्रति अवधित्वं। दिग्भेदं प्रति परमाणूनाम् अवधित्वम् अस्ति वा? अस्ति। एतेन परमाणूनां तदेव स एव अवयवः इति कल्पना क्रियते। परमाणवः सावयवाः अल्पत्वात् घटवत् विपक्षे तेषां दिग्भेदावधित्वं न स्यात्। घटवत् इति दृष्टान्तः। परमाणवः सावयवाः अल्पत्वात् घटवत्। तर्कः कः? विपक्षे न स्यात्, दिग्भेदावधित्वं न स्यात्, दिग्भेदं प्रति अवधयो न स्युः इति तर्कः। आत्मवत्, आत्मनः विपक्षे आत्मवत्, आत्मनि दिग्भेदावधित्वं नास्ति, आत्मनि दिक्सम्बन्धः, दिग्भेदं प्रति, दिग्भेदं निरूपयितुम् आत्मा स्वीकर्तुं शक्यते वा? आत्मानम् आदाय दिग्भेदः वक्तुं शक्यते वा? इमं प्रकोष्ठम् आदाय इदं प्रकोष्ठं स्वीकृत्य इयं दिक् सा दिक् एवं व्यवहर्तुं शक्यते अस्माभिः।
तद्वद् अमूर्तपदार्थम् आदाय शक्यते वा न शक्यते खलु तदेव उच्यते तर्हि परमाणूनामपि दिग्भेदावधित्वमस्ति दिग्भेदावधित्वात् सावयवत्वम् इति परमाणवः सावयवाः अल्पत्वात् घटवत् विपक्षे तेषां दिग्भेदावधित्वं न स्यात् आत्मवदित्यर्थः ननु परमाण्वपेक्षया योऽयं प्राची दक्षिणा इत्यादि दिग्भेदव्यवहारः तदवधित्वेन यः अवयवाः त्वया उच्यन्ते त एव मम परमाणवः इदानीम् अस्माभिः आपादनं कृतं परमाणोः सावयवत्वं स्यादिति तदानीं सः वदति ते परमाणोः अवयवाः न भवन्ति ते अवयवा एव परमाणवः दिग्भेदं प्रति अवधिभूताः ये कल्प्यन्ते ते परमाणोः अवयवाः इति न ते एव परमाणवः इति मया स्वीक्रियते इति तदुच्यते पश्यतु ननु परमाण्वपेक्षया योऽयं प्राची दक्षिणा इत्यादि दिग्भेदव्यवहारः शक्यते कर्तुम् एवं खलु तत्र किं भवति नित्यस्य कालोपाधित्वं न भवति अनित्यानामेव कालोपाधित्वम् अनित्यानां सर्वेषां कालोपाधित्वं भवति एवमेव विभुपदार्थस्य दिगुपाधित्वं न भवति परिच्छिन्नपदार्थः सर्वोपि दिगुपाधिर्भवति ज्ञायते परमाणुरपि परिच्छिन्नः तर्हि अवश्यं दिगुपाधित्वं वक्तव्यं दिगुपाधित्वे सति सावयवत्वम् आगतम् इति अस्माभिः खण्डनं क्रियते चेत् सः वदति तथा न तत्र ये अवयवाः भवता अङ्गीकृताः दिगुपाधिभूताः ते एव परमाणवः न तु तस्य परमाणोरवयवाः इति मास्तु इति चेत् ननु परमाण्वपेक्षया योऽयं प्राची इत्यादि ते एव मम परमाणवः असावयवा ते एव मम परमाणवः तेऽपि सावयवाश्चेत् तदवयवाः एवेत्येवं यतः परं न विभागः स एव निरवयवः परमाणुः इति शङ्कते यां त्वम् इति परिहरति न स्थूलेति अयमर्थः यत् सर्वात्मना विभाग अयोग्यं वस्तु सः परमाणुरिति यदि उच्येत तर्हि ब्रह्मण एव परमाणुसंज्ञा कृता स्यात् एवं खलु सर्वतः यत् इतः परं विभक्तुं न शक्यते स एव परमाणुः इति अन्ततो गत्वा भवता वक्तव्यं स्यात् तर्हि ब्रह्मैव परमाणुशब्देन भवता उक्तः स्यात् तत्र मम विरोधो नास्ति श्रुत्या अणोरणीयान् इति अणुशब्देन ब्रह्मणः व्यपदेशः वर्तते क्वचित् तदेव त्वया स्वीकृतम् इति स्यात् अणोरणीयान् इति वर्तते एषो अणुरात्मा चेतसा वेदितव्यः इति अस्ति एषो अणुरात्मा अणुः आत्मा अणुः अणुशब्देन श्रुतिः सम्यक् व्यवहरति आत्मानं तदेव त्वयापि उक्तं वा इति उपहसति स्थूलसूक्ष्मतारतम्यक्रमेण आपरमकारणात् विनाशोपपत्तेः न स्थूलसूक्ष्मतारतम्यक्रमेण आपरमकारणात् विनाशोपपत्तेः परमकारणपर्यन्तं विनाशः भवेदेव यथा पृथिवी दुणुकापेक्षया स्थूलतमा वस्तुभूतापि विनश्यति ततः सूक्ष्मं सूक्ष्मतरं च पृथिव्येकजातीयकं विनश्यति ततो द्विणुकं तथा परमाणुः पृथिव्येकजातीयत्वात् विनश्येयुः विनश्यन्तः अपि अवयवविभागेनैव विनश्यन्ति इति चेत् नायं दोषः यतो घृतकाठिन्य विलयनवदपि विनाशोपपत्तिम् अवोचामः यथा हि घृत सुवर्णादीनाम् अविभज्यमानानाम् अवयवानाम् अप्यग्निसंयोगात् द्रवभावापत्या काठिन्यविनाशो भविष्यति एवं परमाणूनामपि परमकारणभावापत्या मूर्त्यादिविनाशो भविष्यति भवता अवयवविभागः इति नोच्यते चेदपि परमाणोः स्वरूपभङ्गः भविष्यति इति मया आपादयितुं शक्यते घृतस्य अग्निसंयोगेन यथा द्रवीभावो जायते तद्वद्वा किमपि वक्तव्यम् आपतति परमाणोः स्वरूपविनाशो न भवति भोः इति कश्चित् वादं कुर्यात् तथापि मास्तु नाशः तथापि स्वरूपस्य किञ्चित् प्रच्युतिर्वा भवता वक्तव्या स्यात् घृतस्य अग्निसंयोगेन यथा स्वरूपस्य काठिन्यापगमः जातः तादृशं वा किमपि अवश्यं वक्तव्यमेव भविष्यति पूर्वोक्ततर्कानुसारेण अग्रे यदि गन्तव्यं तर्हि तथा च भवदीयसिद्धान्तहानिः स्यात् तदेव उच्यते यथा हि घृतसुवर्णादीनाम् अविभज्यमानानां नाम अवयवशः विश्लेषणम् अप्राप्नुवताम् अविभज्यमानानाम् अवयवानाम् अपि अग्निसंयोगात् द्रवत्वभावापत्या काठिन्यविनाशो भविष्यति एवं परमाणूनामपि परमकारणभावापत्या मूर्त्यादिविनाशो
भविष्यति परमकारणभावापत्या मूर्त्यादिविनाशो भविष्यति परमकारणपर्यन्तं गत्वापि मूर्त्यादिविनाशो भविष्यत्येव यथा तथा कार्यारम्भोऽपि न अवयवसंयोगेनैव केवलेन भवति क्षीरजलादीनाम् अन्तरेणाप्यवयवसंयोगान्तरं दधि हिमादिकार्यारम्भ दर्शनात् तत्र भवदीयकल्पनायाः क्वचित् अत्रापि भङ्गो वर्तते इति कार्यारम्भाय अवयवसंयोग एव सर्वत्र उपायः इति नास्ति सोऽपि एकः सम्प्रदायः क्वचित् अवयवसंयोगं विनापि कार्यारम्भो दृश्यते तत्र का व्यवस्था क्रियते इति प्रष्टव्यं क्षीरस्य दधिभावप्राप्तिस्थले लोके लोकरीत्या परीक्ष्यमाणे तत्र अवयवसंयोगः इति नास्ति तत्र भवता का कल्पना कर्तव्या मूलपरमाणुपर्यन्तं विश्लेषं प्राप्य अनन्तरं परमाणुद्वयसंयोगेन इति एतत् लोकेन दृष्टमिति लोकदृष्टानुसारेण कल्पना कर्तव्या चेत् लोके इदं दृश्यतां प्रथमतः वस्तूनां निर्माणकाले सर्वत्र वयम् अवयवसंयोगं कृत्वैव वस्तूनां निर्माणं कुर्मः इति नियमो वर्तते वा तर्हि सर्वत्र तथा इति कल्पनीयं स्यात् अदृष्टस्थलेपि तत्र वैशेषिकैरपि परमाणुपर्यन्तं भङ्गं प्राप्य अनन्तरम् अवयवद्वयसंयोगेन दधि आरभ्यते इति कुतः कल्पितं सर्वत्र तथैव दृश्यते लोके इति मत्वा खलु कल्पनीयम् अयम् आरम्भवादः एवं खलु उपपादनीयः प्रथमतः सर्वत्र लोके तथैव दृश्यते वा इति परीक्ष्यतां लोके यत्किञ्चित् दृश्यते यत्र यत्र कार्यारम्भः तत्र सर्वत्र अवयवद्वयसंयोगेन कार्यारम्भः इति नास्ति बहुत्र स्थितं वस्तु अन्यथा भावं प्राप्नोति तत्र लोकदृष्टिः प्रथमतः परीक्षणीया यदा वयं वस्त्वन्तरनिर्माणाय यत्नं कुर्मः सर्वत्र अवयवद्वयसंयोगं कुर्मः इति तु नास्ति अतः अवयवद्वयसंयोगेनैव नूतनकार्योत्पत्तिः इति तु लोकदृष्टानुसारेण कल्पना इति नास्ति भोः अदृश्यं यद् न दृश्यते तस्य तथैव इति कल्पने किं बीजमिति पृच्छामः परमाणुपर्यन्तं विश्लेषं प्राप्यैव क्षीरस्य दधिभावापत्तिः इत्यत्र किं कल्पकं भोः अवयवद्वयं संयोगेन खलु कार्यम् आरभ्यते इति भवता वक्तव्यम् एतत् मुग्धेन त्वया कथं निर्णीतं तदेव उच्यते सर्वत्र लोके तथैव कार्योत्पादकानां ये कर्तारः कर्तॄणां कार्यकर्तॄणां ये कर्तारो भवन्ति ते कथं प्रवर्तन्ते सर्वत्र कार्यजननाय अवयवद्वयसंयोगं कुर्वन्ति वा सर्वत्र एवं नास्ति परीक्ष्यतां लोके तर्हि परमाणुपर्यन्तं विश्लेषं प्राप्य अनन्तरम् अवयव्यन्तरम् आरभ्यते इति कल्पनेपि दृष्टानुसारित्वं नास्ति इति बहुत्र तथा वर्तते तावदेव बहूनां कार्याणाम् उत्पत्तिकाले अवयवद्वयसंयोगे यत्नः दृश्यते तावदेव सामान्यरूपेण वक्तव्यं चेत् पूर्वावस्थां परित्यज्य अन्यावस्थां प्राप्नोति एतदेव लोके दृश्यते तत् क्वचित् अवयवद्वयसंयोगेन स्यात् क्वचित् अन्यथा स्यात् बहुधा अनेके उपायाः लोके दृश्यन्ते अवयवद्वयसंयोगेनापि क्वचित् कार्यान्तरारम्भो दृश्यते यथा तन्तूनां घटस्यैव तथा नास्ति भोः घटस्यैव तथा नास्ति कुलालः पृच्छताम् अवयवद्वयसंयोगं कृत्वा त्वं घटम् उत्पादयसि वा इति न इति वदिष्यति शास्त्राभिप्रायं ज्ञात्वा घटः क्रियते वा कुलालः शास्त्राभिप्रायं न जानाति इति कोऽर्थः कुलालस्य अनुभवं पृच्छ कपालद्वयं पृथक् निर्माय स्थापितम् अनन्तरं संयोजनं क्रियते वा कश्चित् कुलालः तथा कुर्यात् सर्वोपि तथा न प्रायेण तथा न मृत्पिण्डं तत्र चक्रे आरोहयति एवं हस्तेन दृश्यतां द्रष्टुं शक्यते अस्माभिः अवयवद्वयसंयोगः कुत्र दृष्टः किमपि नास्ति एवं नास्ति वा पटे दृश्यते बहु सम्यक् पटे दृश्यते तावदेव पटस्थले पटोत्पत्तावेव दृश्यते घटोपि तव सम्यक् दृष्टान्तो न आरम्भवादे पटस्थले दृश्यते तद् दृष्ट्वा घटस्थले बलात् कल्पितमित्येव कः कुलालः तथा कृतवान् इति न ज्ञायते न ज्ञायते तस्य शास्त्रस्य तथा मर्यादा इति कृत्वा वयं वदामः तदन्यत् तस्य शास्त्रस्य अध्यापनकाले तदीयमर्यादया वक्तव्यं खलु सा मर्यादा इदानीम् अस्माभिः न परीक्ष्यते बालानां शिक्षणकाले तथैव इत्युक्त्वा गन्तव्यं तस्यापि पीठिकां यदा परीक्षामहे परीक्षते इति खलु वक्तव्यं परीक्षामहे तदानीं तत्र मूलं न पश्यामः बहुत्र तथा दृष्टमिति कृत्वा यत्र न दृष्टं तत्रापि तथैव इति त्वया निर्णीतं
एवं नास्ति लोके। तस्मात् सामान्यतः यदा वयं वक्तुं यत्नं कुर्मः तर्हि पूर्वावस्थां परित्यज्य उत्तरावस्थां प्राप्नोति एतावदेव। तत् कथम् इत्युक्ते अनेकधा रीतिः। अतः एकाम् एव रीतिम् अवलम्ब्य इत्थमेव सर्वत्र भवितव्यमिति निश्चित्य अत्यन्तं कल्पनागौरवम् आनयति। किं परमाणुपर्यन्तं विश्लेषं प्राप्य अनन्तरं दणुकक्रमेण दधि उत्पद्यते इति। तत्र कथञ्चित् अस्तु नाम नीलघटः रक्तघटो भवति इत्यत्रापि इयमेव कल्पना। कीदृशं कल्पनागौरवं तत्? पाकवशात् आमपाकनिक्षिप्ते घटे रूपान्तरं यदा उत्पद्यते आपरमाण्वन्तं भङ्गः भवति, पुनः अवयव्यन्तरं जायते इति। प्रत्यभिज्ञा तु भ्रान्त्या इति। स एव अयं घटः इति प्रत्यभिज्ञा भ्रान्त्या सादृश्यनिमित्ता भ्रान्तिः इति कल्पनीयं। कीदृशमिदं कल्पनागौरवं? दृष्टाननुसारित्वं च इति तदेव विमृश्यते। तथा कार्यारम्भोऽपि न अवयवसंयोगेनैव केवलेन भवति, अवयवसंयोगेनापि भवति, प्रकारान्तरेणापि भवति इति लोके दृश्यते। क्षीरजलादीनाम् अन्तरेणाप्यवयवसंयोगान्तरं दधिहिमादि कार्यान्तरारम्भदर्शनात् तदेवं तत्र पश्यतु। जलस्य करकभावः, जलं यदा करकात्वं प्राप्नोति घनीभवति, तत्र किमुच्यते? जलपरमाणूनां संयोगेन इति। तर्हि पूर्वं संयोगो नासीत् वा? इदानीं निबिडावयवसंयोगो जातः इति। तर्हि किं भवति? अयं नूतनसंयोगः इति उच्यते वा? विलक्षणसंयोगः इति वा? तत्र प्रायेण नैयायिकाः कार्यान्तरम् इत्येव न स्वीकुर्वन्ति बहुत्र। एतत् ज्ञायते वा? बहुत्र कार्यान्तरत्वव्यवहारोपि नास्ति। अत्र माला इति वर्तते। माला अनेकतन्तु मुक्ता मणिसम्बन्धेन माला उत्पद्यते। इदं कार्यम् इति न स्वीक्रियते कुत्रचित्। कार्यत्वव्यवहारो नास्ति, अवयवित्वं कुत्रचित् नाङ्गीक्रियते। एवं खलु? सर्वे संयोगाः अवयव्यारम्भकाः न भवन्ति। अन्यथा किं भवति? सर्वे संयोगाः यदि आरम्भकाः तर्हि व्रीहिपुञ्जः अवयवी वा? व्रीहिपुञ्जः अवयवी न। तत्र किं तर्हि कः संयोगः अवयव्यारम्भकः, कः संयोगः अवयवी आरम्भको न इत्येतत् विवेचनीयम्। एकावयव आकर्षणेन समग्रस्य अवयविनः आकर्षणं यत्र भवति तत्रैव सः संयोगः अवयव्यन्तरारम्भकः, अन्यत्र तु न इति किमपि कल्पनम्। इदमपि व्यभिचरितम्। अवगतं वा? एकावयव आकर्षणेन भवतः हस्ते आकर्ष्यमाणे भवानेव एवं समीपे आगच्छति वर्तते इति। एतत् सर्वम् आपाततः कल्पनं। क्वचित् तु वृक्षशाखादिषु व्यभिचारः। वृक्षशाखायाः आकर्षणे कृते वृक्षस्तु तत्र तिष्ठति, शाखा एव आगच्छति इत्यपि वर्तते। तद्रागच्छति एवं व्यवस्थां कर्तुं क्लेशो वर्तते तावदेव। क्लेशः कीदृशः इति तत्र कुत्र अवयव्यन्तर उत्पत्तिः इत्यत्र कोटिक्रमान् पश्यन्तु, तदा ज्ञायते। महान्तं क्लेशं ते अनुभवन्ति इति ज्ञायते। अवयव्यन्तरं कुत्र न इत्यत्र व्यवस्थां कल्पयितुं कोटयः क्रियन्ते खलु तैः, तत्र दृश्यते चेत् ज्ञायते श्रमः कीदृशः इति। अस्तु, तदेवम् असारतर्कसन्दृग्धत्व ईश्वरकारणश्रुतिविरुद्धत्वाच्च श्रुतिप्रवणैश्च शिष्टैः मन्वादिभिः अपरिगृहीतत्वात् अत्यन्तमेव अनपेक्षा अस्मिन् परमाणुकारणवादे कार्या। अत्यन्तमेव अनपेक्षा अस्मिन् परमाणुकारणवादे कार्या। अत्यन्तम् अनपेक्षा कार्या, अत्यन्तम् अपेक्षा न कार्या इत्यपि लभ्यते खलु। एतदेव भाष्यस्वारस्यमादाय ब्रह्मानन्दस्वामिभिः लिखितम्। अत्यन्तम् अनपेक्षा कार्या इत्युक्ते अत्यन्तम् अपेक्षा न कार्या इति पर्युदासपक्षं परित्यज्य प्रतिषेधपक्षः स्वीक्रियते चेत् तत्र वाक्यार्थः लभ्यते।
सन्दृब्धत्वात् सारतरतर्केण अयं वादः न आनीतः इति कृत्वा अनन्तरम् ईश्वरकारणश्रुतिविरुद्धत्वात् ईश्वरकारणत्वं त्यक्तं वा वैशेषिकैः न त्यक्तं निमित्तकारणत्वमात्रम् इति उपादानकारणत्वं त्यक्तम् ईश्वरस्य उपादानकारणत्वम् एतैः त्यक्तं खलु तत् श्रुत्या उक्तं परन्तु एतैः त्यक्तम् अतः अस्मिन् परमाणुकारणवादे अत्यन्तम् अपेक्षा न कार्या इति श्रेयोर्थिभिः इति वाक्यशेषः इत्युक्ते सूत्रस्य अपरिग्रहाच्च अत्यन्तम् अनपेक्षा न कार्या अत्यन्तम् अनपेक्षा कार्या इति वाक्यशेषः अपरिग्रहाच्च मन्वादिभिः शिष्टैः श्रुत्यनुसारिभिः अपरिग्रहाच्च अत्यन्तम् अनपेक्षा कार्या इति वाक्यशेषः अग्रिमम् अधिकरणम् आरम्भणीयमिति चिन्तितं नैव जातम्